नमस्काराः, स्वागतम् अत्र भवतां समेषाम् ई संस्कृतपाठशालायाम्। अहमस्मि ललितकुमारत्रिपाठी, राष्ट्रियसंस्कृतसंस्थानस्य इलाहाबादस्थिते गङ्गानाध्यापरिसरे व्याकरणविभागे आचार्यः। अद्य वयं वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणम् आश्रित्य षष्ठं पाठं पठिष्यामः। अस्मिन् पाठे अस्माभिः पञ्चमीविभक्तेः भेदद्वयम् अध्येष्यते, कारकपञ्चमी, कारकेतरपञ्चमी च। कारकपञ्चम्याम् अस्माभिः अपादाने पञ्चमी पठिष्यते। अपादानसंज्ञाविधायकं प्रथमं सूत्रं वर्तते ध्रुवम् अपाये अपादानम्। एतत् सूत्रम् अधीत्य अस्माभिः अपादानसंज्ञाविधायकानि अन्यानि सूत्राणि अध्येष्यन्ते, यथा भीत्रार्थानां भयहेतुः पराजेरसोढः, वारणार्थानां ईप्सितः जनिकर्तुः प्रकृतिः, भुवः प्रभवः। एवमेव अस्माभिः कारकेतरपञ्चम्याम् अपि यानि सूत्राणि वार्तिकानि च वर्तन्ते तानि अध्येष्यन्ते। अत्र आदौ अस्माभिः अन्यारादितरर्थे दिक्शब्दाञ्चोत्तरपदाजाहियुक्ते इति सूत्रं विस्तरेण अध्येष्यते। ततः परमस्माभिः कर्मप्रवचनीयोगे पञ्चम्याः सूत्रम् अधीत्य पञ्चमी विधाने कर्मप्रवचनीसंज्ञायाः सम्बद्धानि सूत्राणि अध्येष्यन्ते। अन्ते च अस्माभिः हेत्वर्थे पञ्चमी अपि पठिष्यते। अस्य विधायकं सूत्रं वर्तते विभाषा गुणे अस्त्रियां। पुनश्च अस्माभिः पृथग् विना नानाभिस्तृतीयानतरस्यां कर्णे च स्तोकाल्पकृच्छ्रकतिपयस्यासत्त्ववचनस्य इति सूत्रम् अध्येष्यते। सम्प्रति वयं पञ्चमीपाठं पठामः। यथा वयं जानीमः, विभक्तेः तावत् कारकरूपम् अर्थं तद्भिन्नं च अर्थं बोधयन्ति। अतः विभक्तीनां कारकविभक्तित्वेन, कारकेतरविभक्तित्वेन च द्विधा विभागः क्रियते। पञ्चमीविभक्तेः अपि द्विधा विभागः वर्तते, कारकपञ्चमी, कारकेतरपञ्चमी च। कारकपञ्चमी तावत् प्राधान्येन अपादाने पञ्चमी भवति। विभागे साध्ये यत् अवधिहूतं भवति तद् अपादानम् उच्यते। किञ्च यत्र विभागः स्पष्टरूपेण नैव ज्ञायते तत्रापि अपादाने पञ्चमी दृश्यते। अतः पाणिनिना नैकानि अपादानसंज्ञाविधायकानि सूत्राणि रचितानि। सम्प्रति वयम् अपादानसंज्ञाविधायकानि सूत्राणि पठिष्यामः। ध्रुवमपाये अपादानम्। अपायो विश्लेषः, तस्मिन् साध्ये ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात्। त्रिपदमिदं संज्ञासूत्रं ध्रुवमिति प्रथमैकवचनान्तम्, अपाये इति सप्तम्येकवचनान्तम्, अपादानम् इति प्रथमैकवचनान्तं पदं, कारके इति अधिक्रियते। अपायः विश्लेषः, पृथग् भावः, ध्रुवम् अवधिः, यतः किञ्चित् पृथग् भवति। द्वयोः संयुक्तयोः अन्यतरस्य चलनात् विश्लेषः जायते। तत्र यत् तादृशचलनस्य अनाश्रयभूतं तदेव अत्र ध्रुवपदेन विवक्षितं। प्रकृतधात्वर्थस्य अनाश्रयत्वे सति तज्जन्यविश्लेषस्याश्रयत्वं ध्रुवत्वम्। एवं रूपेणापि अवधित्वं परिभाष्यते। तद्यथा ग्रामाद् आयाति इत्यत्र आगमनक्रियायाः अनाश्रयः सन् तज्जन्यविश्लेषस्य आश्रयः ग्रामः वर्तते, अतः स भवति अवधिः, तस्य भवति अपादानसंज्ञा। अपादाने पञ्चमी। ग्रामात् आयाति, धावतो अश्वात् पतति, कारकं किं, वृक्षस्य पर्णं पतति, जुगुप्साविरामप्रमादार्थानाम् उपसङ्ख्यानं, पापात् जुगुप्सते, विरमति, धर्मात् प्रमाद्यति। द्विपदमिदं सूत्रम्। अपादाने इति सप्तम्येकवचनान्तं, पञ्चमी इति प्रथमैकवचनान्तम्, अनभीते इति अधिक्रियते। अनभीते अपादाने पञ्चमी स्यात् इति सूत्रार्थः। ग्रामाद् आयाति इति उदाहरणं।
धावतो अश्वात् पतति। अत्र यद्यपि अश्वः धावनक्रियायाः आश्रयः वर्तते, किञ्च प्रकृतधातुवाच्य पतनक्रियायाः अनाश्रयः सन् पतनक्रियाजन्यविश्लेषस्य सः आश्रयः, अतः तस्य अवधित्वे न किञ्चित् बाधकम्। पर्वतात् पततः अश्वात् पतति देवदत्तः इत्यत्र अश्वस्य विश्लेषजनक्रियानाश्रयः कुड्यादिः अश्वस्य पतनक्रियाजन्यविश्लेषस्य आश्रयः, अतः पततः अश्वस्य अवधिः। पतन् अश्वश्च पततः देवदत्तस्य पतनक्रियानाश्रयः सन् तस्य पतनक्रियाजन्यविश्लेषाश्रयः, अतः पततः देवदत्तस्य सः अवधिः। परस्परस्मात् मेषा उपसर्तः इत्यत्र यद्यपि उभयोः मेषयोः श्रीधात्वर्थभूता अपसरणक्रियापि वर्तते, तथापि एकनिष्ठाम् अपसरणक्रियां प्रति अपरस्य अपादानत्वं सिध्यति। अतेव वाक्यपदीये उक्तम् अपाये यद् उदासीनं चलं वा यदि वाचलं ध्रुवमेव अतदावेशात् तदापादानमुच्यते। पततो ध्रुव एवाश्वो यस्माद् अश्वात् पतत्यसौ तस्याप्यश्वस्य पतने कुड्यादिध्रुवमिष्यते। मेषान्तरक्रियापेक्षम् अवधित्वं पृथक् पृथक्, मेषयोः स्वक्रियापेक्षम् अवधित्वं पृथक् पृथक्। सम्प्रति वयम् अत्र समागतं वार्तिकं पठामः। जुगुप्साविरामप्रमादार्थानाम् उपसङ्ख्यानं पापात् जुगुप्सते विरमति धर्मात् प्रमाद्यति इति उदाहरणानि। जुगुप्सा विराम प्रमादार्थकधातुयोगे जुगुप्साविषयस्य विरामविषयस्य प्रमादविषयस्य च अपादानसंज्ञा भवति। यथा पापात् जुगुप्सते, अत्र जुगुप्सायाः विषयः पापं, पापविषये कुत्सितबुद्ध्या न रमते इत्यर्थः। एवमेव पापात् विरमति, पापविषये न प्रवर्तते इत्यर्थः। धर्मात् प्रमाद्यति, धर्मविषये मुह्यति इत्यर्थः। संयोगपूर्वको विश्लेषो विभागः अत्र नास्ति, अतः इदं वार्तिकम्। किञ्च भाष्यकारः बुद्धिकृतं संयोगपूर्वकं विभागं परिकल्प्य एतद् वार्तिकं प्रत्याख्यातवान्। इदानीं सूत्रं भीत्रार्थानां भयहेतुः। भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात्। चोरात् बिभेति, चोरात् त्रायते। भयहेतुः किम्? अरण्ये बिभेति, त्रायते वा? भीत्रार्थानामिति षष्ठी बहुवचनान्तं, भयहेतुः इति प्रथमैकवचनान्तं, कारके इति अधिक्रियते, अपादानम् इति अनुवर्तते। भयार्थकानां त्राणार्थकानां च धातूनां प्रयोगे भयहेतुः अपादानसंज्ञं स्यात् इति सूत्रार्थः। चोराद् बिभेति, चोरात् त्रायते इति उदाहरणं। चोराद् बिभेति इत्यत्र भयहेतुः चोरः, चोरेण हेतुना इत्यर्थः। हेतुतृतीया अत्र प्राप्ता। चोरात् त्रायते, चोरेण हेतुना आत्मानं तत्कृतघातादिनिवृत्त्यै रक्षति इत्यर्थः। भयहेतुः किम्? अरण्ये बिभेति, त्रायते वा? सूत्रे भयहेतुः इति पदं न उपादीयते चेत् अरण्ये सिंहाद् बिभेति इत्यादौ भयार्थकधातुप्रयोगे अरण्यस्यापि अपादानसंज्ञा स्यादिति तद्वारणार्थं भयहेतुः इत्यस्य उपादानं। तथा हि भयहेतुः इत्यस्य अभावे भीत्रार्थानां प्रयोगे कारकम् अपादानं स्यात् इति सूत्रार्थः सम्पद्येत। तथा सति सर्वस्यापि कारकस्य अपादानसंज्ञा प्राप्ता, सा मा भूत्, केवलं भयहेतोरेव भवेत्। अतः भयहेतुग्रहणम् इति तात्पर्यम्। भयहेतुग्रहणाभावेऽपि अरण्यस्य अपादानत्वे अधिकरणत्वे च प्राप्ते परत्वात् अधिकरणसंज्ञैव भविष्यति। सूत्रे भयहेतुग्रहणं चिन्त्यप्रयोजनम् इत्यपि एकः विचारः वर्तते। तत्त्वबोधनीकारस्तु भयहेतुग्रहणाभावे कारकशेषत्वविवक्षायाम् अतिप्रसङ्गः स्यात् इत्यपि पक्षं प्रस्तौति। नागेशभट्टस्तु भयहेतुग्रहणाभावे इदं सूत्रं सर्वासामेव कारकसंज्ञानाम् अपवादः स्यात्, अतः अपवादत्वात् अरण्ये बिभेति इत्यत्र अरण्यस्यापि अपादानत्वम् एव स्यात्, अतः भयहेतुग्रहणम् उचितम् इति प्रतिपादयति। सम्प्रति पराजयरसोढः इति सूत्रं। पराजयेः प्रयोगे असह्यो अर्थोपादानं स्यात्। अध्ययनात् पराजयते, ग्लायति इत्यर्थः। असोढः किं? शत्रून् पराजयते, अभिभवति इत्यर्थः। द्विपदमिदं संज्ञासूत्रं
पराजयः इति षष्ठीकवचनान्तम्, असोढः इति प्रथमैकवचनान्तम्, कारकम् इति अधिक्रियते, अपादानम् इति अनुवर्तते। असोढः इत्यत्र अक्ताप्रत्ययस्य भूतकालरूपः अर्थः अविवक्षितः। परापूर्वक जीधातोः प्रयोगे असह्यः अर्थः अपादानं भवतीति सूत्रार्थः सम्पद्यते। अध्ययनात् पराजयते इति उदाहरणम्। अत्र पराजयतेः इत्यस्य अर्थः ग्लायति। अत्र कारकशेषत्वेन षष्ठ्यां प्राप्तायाम् इदं सूत्रमिति श्रीमतः भट्टोजिदीक्षितस्य मतम्। तदनुसारम् अध्ययनसम्बन्धिनी ग्लानिः इत्यर्थः। बाल्मनोरमाकारस्तु हेतुतृतीयापवादोऽयम् इति प्रतिपादयति। तथा हि असहनात् ग्लायति इत्यर्थः। यदा तु असहनात् निवर्तते इत्यर्थः, तदा तु ध्रुवम् अपाये अपादानम् इत्येव सिद्धम्। असोढः किं शत्रून् पराजयते अभिभवति इत्यर्थः। अयं भावः परापूर्वकजी धातोः एकः अर्थः असहनम्। तस्मिन् अर्थे अयं धातुः अकर्मकः। अपरः अर्थः अभिभवः। अस्मिन् अर्थे अयं धातुः सकर्मकः। सूत्रे असोढः इति पदस्य उपादानेन यदा अस्य धातोः अर्थः असहनं, तदा असह्यार्थस्य अपादानसंज्ञा भवति। यदि सूत्रे असोढः इति पदं न दीयेत, तदा पराजयेः प्रयोगे अपादानम् इत्येव अर्थः स्यात्। सम्प्रति वारणार्थानाम् ईप्सितः इति सूत्रम्। प्रवृत्तिविघातो वारणं, वारणार्थानां धातूनां प्रयोगे ईप्सितोऽर्थो अपादानं स्यात्। यवेभ्यः गां वारयति, ईप्सितः किं यवेभ्यः गां वारयति क्षेत्रे। द्विपदमिदं संज्ञासूत्रं। वारणार्थानामिति षष्ठीकवचनान्तम्, ईप्सितः इति प्रथमैकवचनान्तं, वारणम् अर्थः येषां ते वारणार्थाः तेषां वारणार्थानां। कारके इति अधिक्रियते, अपादानम् इति अनुवर्तते। संज्ञासूत्रमिदं प्रवृत्तिविघातः प्रवृत्तिविमुखीकरणं वारणम्। यथा देवदत्तः यवेभ्यः गां वारयति इत्यत्र भक्षणानुकूलव्यापारः गोः प्रवृत्तिः। एतादृशव्यापारात् गोः विमुखीकरणरूपः देवदत्तस्य व्यापारः वारणम्। गोः भक्षणानुकूलः व्यापारः यथा न स्यात्, तथा व्यापारं देवदत्तः करोति। अत्र वारिधातोः अर्थः प्रवृत्तिभावजनकव्यापारः। यत्र यादृशी प्रवृत्तिः, तत्र तादृशप्रवृत्तिभावजनकः व्यापारः वारणम् उच्यते। यथा गोः यवेभ्यः वारयति इत्यत्र भक्षणानुकूलव्यापाराभावानुकूलव्यापारः वारणम्। माता बालकम् अग्नेः वारयति इत्यत्र संयोगानुकूलव्यापाराभावानुकूलव्यापारः वारणं भवति। अनेन सूत्रेण वारणार्थकधातुप्रयोगे ईप्सितस्य अपादानसंज्ञा क्रियते। ईप्सिततमस्य तु कर्तुरीप्सिततमम् इत्यनेन कर्मसंज्ञा भवति। अतः यवेभ्यः गां वारयति इत्यत्र ईप्सितानां यवानाम् अपादानसंज्ञा गोः कर्मसंज्ञा भवति। सम्प्रति एतद्विचारणीयं यत् यवाः ईप्सिताः कथं, गौश्च ईप्सिततमा कथम्। अत्र विषये श्रीमतः नागेशभट्टस्य व्याख्यानं प्रस्तुमः। श्रीमान् नागेशभट्टः वदति यत् प्रकृष्टम् ईप्सितं तदेव भवति यत् प्रकृतधातोः प्रधानव्यापारेण प्रयोज्यफलस्य आश्रयत्वेन विवक्षितं भवति। ईप्सितं तु तद्भवति यत् प्रकृतधातोः प्रधान अप्रधान एतद् अन्यतरेण प्रयोज्यफलस्य आश्रयत्वेन विवक्षितं भवति। एवं च अत्र ईप्सिततमा गौः भवति, ईप्सिताः यवाः भवन्ति। अत्र वारिधातुः वर्तते, अस्य अर्थः वर्तते भक्षणानुकूलव्यापाराभावानुकूलव्यापारः। अत्र प्रधानः व्यापारः भक्षणानुकूलव्यापाराभावजनकः व्यापारः भवति। स व्यापारः देवदत्ते वर्तते। तस्य व्यापारस्य प्रयोज्यं फलं भवति भक्षणानुकूलव्यापाराभावः। तस्य आश्रयत्वेन गौः विवक्षिता, अतः गौः ईप्सिततमा भवति। अत्र अप्रधानः व्यापारः गोः भक्षणानुकूलव्यापारः। भक्षणानुकूलव्यापारः गलविलासंयोगानुकूलव्यापारः भवति। गलविलासंयोगानुकूलव्यापारेण प्रयोज्यं फलं भवति गलविलासंयोगः। तस्य संयोगस्य आश्रयत्वेन विवक्षिताः यवाः। अतः अत्र अप्रधानव्यापारप्रयोज्यफलाश्रयाणां यवानाम् ईप्सितत्वम् आयाति। यवानाम् ईप्सितत्वात् अपादानसंज्ञा भवति। गोः ईप्सिततमत्वात् कर्मसंज्ञा भवति। अत एव कर्तुरीप्सितमं कर्म इत्यत्र ईप्सित ईप्सिततमयोः विषयविभागार्थं
तम ग्रहणम अपि आवश्यकं भवति। ईप्सितः किं यवेभ्यो गां वारयति क्षेत्रे, यदि सूत्रे ईप्सितः इति पदं न स्यात् तर्हि वारणार्थानाम् इत्येवं सूत्रस्वरूपं स्यात्। तथा सति वारणार्थानां धातूनां प्रयोगे कारकम् अपादानसंज्ञं स्यात् इत्यर्थः ज्ञायेत। एवं सति अधिकरणकारकस्यापि कर्मसंज्ञा स्यादिति भावः। ईप्सितग्रहणस्य विषये अयमपि विचारः तत्त्वबोधनीटीकायां वर्तते यत् अत्र ईप्सितग्रहणं न स्यात् तथापि क्षेत्रे इत्यस्य अपादानसंज्ञायाम् अधिकरणसंज्ञायां प्राप्तायां परत्वात् अधिकरणसंज्ञा एव स्यात्। अतः अधिकरणस्य शेषत्वविवक्षायाम् इदं प्रत्युदाहरणं। सम्प्रति अन्तर्धौ येन अदर्शनम् इच्छति इति सूत्रं व्यवधाने सति यत् कर्तृकस्य आत्मनो दर्शनस्य अभावमिच्छति तद् अपादानं स्यात्। मातुः निलीयते कृष्णः, अन्तर्धौ किं चौरान् न दृदिक्षते। इच्छति ग्रहणं किम् अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात्। देवदत्तात् यज्ञदत्तो निलीयते। चतुष्पदमिदं संज्ञासूत्रम्। अन्तर्धौ इति सप्तम्येकवचनान्तं, येन इति तृतीयैकवचनान्तम्, अदर्शनम् इति द्वितीयैकवचनान्तम्, इच्छति इति प्रथमपुरुषैकवचनान्तं पदं। न दर्शनम् अदर्शनं, नहि तत्पुरुषः समासः। कारके इति अधिक्रियते, अपादानम् इति अनुवर्तते। अन्तर्धि व्यवधानम्। अन्तर्धौ व्यवधाने सतीति। व्यवधानेन इति तात्पर्यं येन इत्यत्र कर्तरि तृतीया, आत्मनः इति दर्शनस्य कर्म अध्याहारलभ्यं। मातुर्निलीयते कृष्णः इति उदाहरणं। माता न पश्येत् इति इच्छया कृष्णः कुड्यादिना प्रच्छन्नः भवति। अतः कृष्णः मातृकर्तृक आत्मकर्मकदर्शनस्य अभावमिच्छति इति प्रतीयते। यत्कर्तृक आत्मकर्मकदर्शनस्य कृष्णः अभावम् इच्छति सा अत्र माता वर्तते। अतः मातुः अपादानत्वं सिध्यति। निलीयते इति निपूर्वकात् लिङ्श्लेषणे इति ष्यन् विकरणधातोः रूपम्। इदं सूत्रं कर्तृतृतीयायाः अपवादभूतं षष्ठ्यपवादभूतं वा इति बालमनोरमाकारः ब्रूते। तत्त्वबोधनीकारस्तु शेषष्ठ्यपवादोऽयम् इति मनुते। आख्यातोपयोगे नियमपूर्वकविद्यास्वीकारे वक्ता प्राक्संज्ञः स्यात्। उपाध्यायाद् अधीते उपयोगे किं नटस्य गाथां शृणोति। द्विपदमिदं संज्ञासूत्रम्। आख्याता इति त्रिजन्तस्य प्रथमैकवचनान्तम्, उपयोगे इति सप्तम्येकवचनान्तं, कारके इति अधिक्रियते, अपादानम् इति अनुवर्तते। आख्याता उपदेष्टा, वक्ता, अध्यापयिता वा। अत्र उपयोगः नियमपूर्वकविद्याग्रहणं। नियमपूर्वकविद्यास्वीकारे आख्याता अपादानसंज्ञः भवति। उपाध्यायात् अधीते इति उदाहरणं नियमपूर्वकविद्यायाः स्वीकर्ता शिष्यः। अतः शिष्यः कर्ता, तस्य अध्यापयिता उपाध्यायः। अतः उपाध्यायः अपादानम्। उपाध्यायशब्दात् पञ्चमी। उपयोगे किं नटस्य गाथां शृणोति। सूत्रे उपयोगे इति पदस्य उपादानेन नियमपूर्वकविद्याग्रहणे एव इयं संज्ञा प्रवर्तते। नटस्य गाथां शृणोति इत्यत्र गाथाकर्मकस्य नटसम्बन्धिश्रवणस्य नियमपूर्वकविद्यास्वीकाराभावात् अत्र अपादानसंज्ञा न भवति। जनि कर्तुः प्रकृतिः इति सूत्रं। जायमानस्य हेतुः अपादानं स्यात्। ब्रह्मणः प्रजाः प्रजायन्ते। द्विपदमिदं संज्ञासूत्रं। जनि कर्तुः इति षष्ठैकवचनान्तं, प्रकृतिः इति प्रथमैकवचनान्तं पदं। जनेः कर्ता, जनि कर्ता, तस्य जनि कर्तुः षष्ठी तत्पुरुषः समासः। कारके इति अधिक्रियते, अपादानम् इति अनुवर्तते। अनेन सूत्रेण निमित्तकारणस्य उपादानकारणस्य च उभयोः अपादानसंज्ञा विज्ञेया। यथा पुत्रात् प्रमोदः जायते इत्यत्र पुत्रः प्रमोदस्य हेतुः। गोमयात् वृश्चिकाः जायन्ते इत्यत्र गोमयाः उपादानकारणं। ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्र ब्रह्मणः इति पदेन हिरण्यगर्भस्य ब्रह्मणः विवक्षायां ब्रह्मा इति निमित्तकारणं। वेदान्तोक्तमायोपहितचैतन्यस्य विवक्षायां ब्रह्म इति उपादानकारणं। सम्प्रति भुवः प्रभुवः इति सूत्रं पठामः। भवनं भूः, भूः कर्तुः प्रभुवस्तथा, हिमवतो गङ्गा प्रभवति तत्र प्रकाशते इत्यर्थः। द्विपदमिदं संज्ञासूत्रं। भुवः इति षष्ठैकवचनान्तं, प्रभवः इति प्रथमैकवचनान्तं। भुवः कर्ता, भूकर्ता, तस्य भूकर्तुः षष्ठी तत्पुरुषः समासः। कारके इति अधिक्रियते,
अपादानं कर्तुः इति अनुवर्तते। भवनं भूः संपदादित्वात् कि प्रभवति इत्यस्य प्रथमं प्रकाशते इत्यर्थः। अतः प्रभवः प्रथमप्रकाशस्थानं, प्रभवति इत्यस्य उत्पत्त्यर्थः नास्ति गङ्गायाः ततः उत्पत्तिभावात्। अतः जनिकर्तुः इत्यनेन अस्य गतार्थता न शङ्क्या। लेब्लोपे कर्मण्यधिकरणे च लिबन्तस्य अदर्शने अप्रयोगे सति गम्यमानतदर्थं प्रति कर्मणि अधिकरणे च पञ्चमी भवति। यथा प्रासादात् प्रेक्षते प्रासादम् आरुह्य प्रेक्षते इत्यर्थः, आसनात् प्रेक्षते आसने उपविश्य प्रेक्षते इत्यर्थः, श्वशुरात् जिह्रेति श्वशुरं वीक्ष इत्यर्थः। प्रासादात् प्रेक्षते इत्यत्र लिबन्तस्य आरुह्य इति पदस्य लोपः अस्ति, अतः लुप्तलिबन्तस्य कर्मवाचकात् प्रासादशब्दात् पञ्चमी विभक्तिः जाता। एवमेव आसनात् प्रेक्षते इत्यत्र उपविश्य इति लिबन्तं लुप्तं वर्तते, तस्य कर्म आसनं ततः पञ्चमी भवति। श्वशुरात् जिह्रेति इत्यत्र वीक्ष्य इति लिबन्तं लुप्तं वर्तते, तस्य कर्म श्वशुरः वर्तते। लेप् प्रत्ययान्तस्य अप्रयोगे कथं तदर्थं प्रतिकर्मत्वम् इति जिज्ञासायाम् उच्यते गम्यमानापि क्रिया कारकविभक्तीनां निमित्तं। प्रकरणादिना गम्यमाना क्रिया अपि कारकविभक्तीनां निमित्तं भवति। गम्यमानक्रियामादाय कारकप्रयोगः व्यवहारे प्रचलितः दृश्यते। यथा कस्मात् त्वम् इति प्रश्ने कस्मात् इत्यत्र अपादानत्वम् आगतः इति गम्यमानक्रियाम् आदाय वर्तते। एवमेव नद्याः इति उत्तरेपि आगतः इति अध्याहृतक्रियाम् आदाय नद्याः इत्यस्य अपादानत्वम्। अस्माभिः अपादानसंज्ञाविधायकानि सूत्राणि अधीतानि। अपादाने पञ्चमी अपि अस्माभिः ज्ञाता। अपादानम् अतिरिच्य पञ्चमी अन्यत्र कुत्र कुत्र भवति इत्यपि अस्माभिः संक्षेपेण ज्ञास्यते। इतश्च अध्वकारनिमानं ततः पञ्चमी, येन अवधिना अध्वनः कालस्य वा निमानं परिच्छेदः गम्यते ततः पञ्चमी विभक्तिः भवति। यथा वनात् ग्रामः योजनं योजने वा, अत्र वनं ग्रामं प्रति अध्वपरिच्छेदे अवधिः वर्तते, अतः वनाद् इत्यत्र पञ्चमी भवति। तद्युक्ताद् अध्वनः प्रथमा सप्तम्यौ, तेन पञ्चम्यन्तेन युक्तात् अन्वितात् अध्ववाचिनः प्रथमा सप्तम्यौ भवतः। वनाद् ग्रामः योजनं योजने वा इत्यत्र अध्ववाचकाद् योजनशब्दात् प्रथमा सप्तमी च भवतः। कालात् सप्तमी च वक्तव्या, पञ्चम्यन्तेन अन्वितात् कालवाचिनः सप्तमी वक्तव्या। यथा कार्तिक्या आग्रहायणी मासे, अत्र अवधिभूतात् कार्तिकीशब्दात् यतश्चाद्धुकालनिमानम् इत्यनेन पञ्चमी, कालवाचकात् मासशब्दाच्च सप्तमी विभक्तिः भवति। इदानीं वयम् अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाहियुक्ते इति सूत्रं पठामः। एतैर्योगे पञ्चमी स्यात् अन्य इत्यर्थग्रहणम्, इतरग्रहणं प्रपञ्चार्थम्, अन्यो भिन्न इतरो वा कृष्णात् आराद्वनात् ऋते कृष्णात् पूर्वो ग्रामात् दिशि दृष्टः शब्दः दिक्शब्दः, तेन सम्प्रति देशकालवृत्तिना योगेऽपि भवति। चैत्रात् पूर्वः फाल्गुनः, अवयववाचि योगे तु न, तस्य परमा मृडितम् इति निर्देशात् पूर्वं कायस्य अञ्चूत्तरपदस्य तु दिक्शब्दत्वेऽपि षष्ठ्यतसर्थ इति षष्ठीं बाधितुं पृथग्ग्रहणम्। प्राक् प्रत्यग्वा ग्रामात्, आच् दक्षिणाग्रामात्, आहि दक्षिणाहि ग्रामात्, अपादाने पञ्चमी इति सूत्रे कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थयोगे पञ्चमी, भवात् प्रभृति आरभ्य वा सेव्यो हरिः, अपपरिबहिः इति समासविधानाज्ञापकात् बहिर्योगे पञ्चमी, ग्रामात् बहिः। एकपदमिदं सूत्रम् अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाहि युक्ते इति सप्तम्येकवचनान्तम्, अन्यश्च आराच्च इतरश्च ऋते च दिक्शब्दश्च अञ्चूत्तरपदं च आच्च आहिश्च इति अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाह्यः, तैः युक्तम् अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाहि युक्तं, तस्मिन् अन्यारादितरर्थे दिक्शब्दाञ्चुत्तरपदा जाहि युक्ते, द्वन्द्वगर्भ तृतीया तत्पुरुषसमासः पञ्चमी इति अनुवर्तते। अन्य आरात् इतर ऋते दिक्शब्द अञ्चूत्तरपद आच आहि इत्येतैः योगे पञ्चमी विभक्तिः भवति इति सूत्रार्थः। अन्य
इत्यर्थग्रहणम् इतरग्रहणं प्रपञ्चार्थम् अन्यो भिन्न इतरो वा कृष्णात्। अत्र सूत्रे अन्य इत्यर्थग्रहणं कर्तव्यं तेन तत्पर्यायाणाम् अपि प्रयोगे पञ्चमी भवति, तथा च अन्यार्थस्य इतरस्य ग्रहणं नापेक्षितम्। अन्यः कृष्णात्, भिन्नः कृष्णात्, इतरः कृष्णात् इत्यादीनि उदाहरणानि। अन्यशब्दस्य अर्थः भेदवान् इति वर्तते। अन्यार्थत्वेन भिन्न इतर इत्यनयोः ग्रहणं भवति। नागेशभट्टस्यानुसारम् अत्र भेदस्यापि ग्रहणं भवति। न विभक्ते इति सूत्रे भेदार्थकविभक्तिपदस्य व्याख्यानात् तेन घटात् भेदः इत्यपि प्रयोगः जायते। तस्यैव सम्बन्धित्वेन विवक्षायां घटस्य भेदः इत्यपि प्रयोगः साधु। आराद् वनात्, वनस्य दूरे समीपे वा इत्यर्थः। अत्र दूरान्तिकार्थैः षष्ठ्यन्तरस्याम् इत्यनेन विकल्पेन पञ्चमी षष्ठी च प्राप्ते। तस्य सूत्रस्य इदम् अपवादभूतं सूत्रं वर्तते। ऋते कृष्णात्, क्वचित् ऋते इत्यस्य प्रयोगे द्वितीयापि दृश्यते, यथा क्व कर्म प्रध्वंसः फलति पुरुषाराधनं ऋते इति शिवरहस्ये। एतादृशेषु प्रयोगेषु द्वितीयायाः उपपादनं तावत् द्वितीयाप्रकरणे उपसर्पतसोः इति वार्तिके उक्तेन ततोऽन्यत्रापि दृश्यते इति वचनेन व्याख्याकारैः कृतम्। पूर्वो ग्रामात्, ग्रामात् पूर्वदिग्वर्ति ग्रामः इत्यर्थः। दिशि दृष्टः शब्दः दिक्शब्दः, तेन सम्प्रति देशकालवृत्तिना योगेऽपि भवति। दिक्शब्दः इत्यत्र मध्यमपदलोपी समासः। कदाचित् दिग्वाचकानाम् इदानीं देशकालवाचकानामपि ग्रहणम् इष्टम्। चैत्रात् पूर्वः फाल्गुनः इति उदाहरणम्। अत्र कालवाचकस्य पूर्व इति शब्दस्य योगे पञ्चमी। अत्र एतद् अवधेयं यत् दिग्वाचकेन रूढ्या पूर्वादयः एव गृह्यन्ते, न तु ऐन्द्रीककुवादयः। अवयववाचियोगे तु न, तस्य परमा मृडितम् इति निर्देशात्। अतः पूर्वं कायस्य, कायस्य शरीरस्य पूर्वावयवः इति हि तदर्थः। अत्रेयं जिज्ञासा यत् दिक्शब्दत्वेन अञ्चूत्तरपदानां प्राक् प्रत्यगादिशब्दानामपि ग्रहणं सिद्धमेव। सूत्रे अञ्चूत्तरपदस्य ग्रहणं किमर्थम् इति चेत् मूले उक्तम्, अञ्चूत्तरपदस्य तु दिक्शब्दत्वेऽपि षष्ठ्यतसर्थप्रत्ययेन इति षष्ठीं बाधितुं पृथग्ग्रहणं। प्राक् प्रत्यग् वा ग्रामात् अयं भावः। दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रे निर्दिष्टेषु दिग्देशकालेषु अर्थेषु अस्तातेः अपवादः दक्षिणोत्तराभ्याम् अतसुच इत्यनेन अतसुच विधीयते। अतसुचः अर्थाः तावत् दिग्देशकालाः। षष्ठी अतसर्थप्रत्ययेन इति सूत्रेण अतसुजर्थे षष्ठी विधीयते। षष्ठ्यतसर्थप्रत्ययेन इत्यत्र अतस इत्यनेन अतसुच इत्यस्य ग्रहणं भवति। अतसः अर्थः यस्य प्रत्ययस्य सः अतसर्थप्रत्ययः। अस्तादिप्रभृतयः पञ्चप्रत्ययाः अतसर्थप्रत्ययाः सन्ति, तदन्तेन योगे षष्ठी भवति इति तदर्थः। षष्ठ्यतसर्थप्रत्ययेन इति प्राप्तां षष्ठीं बाधितुम् अत्र अञ्चूत्तरपदस्य ग्रहणं। प्राक् ग्रामात्, प्रत्यक् ग्रामात् इति उदाहरणं। प्राक् ग्रामात् इति प्राच्यां, प्राच्याः, प्राचीवादिक् प्राक्। अत्र दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रेण अस्तातिप्रत्यये कृते तस्य अञ्चेर्लुकि लुक् तद्धितलुगि इति स्त्रीप्रत्ययस्य लुगि प्राग् इति सिध्यति। प्राग् ग्रामात् इत्यत्र प्राग् इत्यस्य अर्थः प्राच्यां, प्राच्याः वा वर्तते। अत्र षष्ठ्यतसर्थप्रत्ययेन इति प्राप्तां षष्ठीं प्रबाध्य पञ्चमी। एवमेव अन्यानि अञ्चूत्तरपदस्य उदाहरणानि बोध्यानि। आहि प्रत्यान्तस्य उदाहरणं दक्षिणाहि ग्रामात्। अत्र षष्ठ्यतसर्थप्रत्ययेन इति प्राप्तां षष्ठीं प्रबाध्य पञ्चमी भवति। भवात् प्रभृति आरभ्य वा सेव्यः हरिः इत्यादौ कथं पञ्चमी इति जिज्ञासां प्रशमयति अपादाने पञ्चमी इति सूत्रे कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थयोगे पञ्चमी। भवात् प्रभृति आरभ्य वा सेव्यः हरिः अपादाने पञ्चमी इति सूत्रे कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थकशब्दानां योगे पञ्चमी भवति इत्यपि ज्ञेयं। तेन भवात् प्रभृति सेव्यः हरिः इत्यादयः प्रयोगाः सम्पद्यन्ते। अपपरिबहिरञ्चवः इति समासविधानाज्ञापकात्
बहिर्योगे पंचमी ग्रामाद् बहिः अपपरिबहिरञ्च वः पञ्चम्या इत्यस्मिन् सूत्रे बहिः इत्यनेन सह पञ्चम्यन्तस्य समासविधानात् बहिः योगे पञ्चमी भवति यथा ग्रामाद् बहिः ज्ञापकसिद्धं न सर्वत्र अतः करभस्य करभो बहिः इत्यत्र षष्ठी अपि साध्वी। सम्प्रति वयं पञ्चमी विभक्ति सम्बद्धानि अवशिष्टानि सूत्राणि संक्षेपेण पठिष्यामः। अस्माभिः द्वितीया सम्बद्धानि कर्मप्रोचनी संज्ञा विधायक सूत्राणि द्वितीया विभक्तौ अधीतानि। कर्मप्रोचनी योगे द्वितीया विभक्तिः अपि अस्माभिः अधीता। सम्प्रति अस्माभिः एतदपि ज्ञातव्यं यत् कर्मप्रोचनी योगे क्वचित् पञ्चमी अपि भवति। कर्मप्रोचनी संज्ञकानाम् अप आङ् परि प्रति इत्येतेषां योगे पञ्चमी भवति। एतेषां कर्मप्रोचनी संज्ञा कदा भवति इति विचार्यते। वर्धने अर्थे द्योत्ते अप परि इत्यनयोः कर्मप्रोचनी संज्ञा भवति। तदर्थं सूत्रं वर्तते अपपरिवर्जने मर्यादा अभिविधिचार्थे आङ् कर्मप्रोचनी संज्ञा भवति। तेन विना मर्यादा तेन सह अभिविधि आङ्गः कर्मप्रोचनी संज्ञा विधायकं सूत्रं वर्तते आङ् मर्यादा वचने। अत्र वचनग्रहणात् अविधौ अपि कर्मप्रोचनी संज्ञा भवति। अस्य इत्थं व्याख्यानं क्रियते। मर्यादा शब्दः यत्र तत् मर्यादा वचनम् आङ् मर्यादाभिविध्योः इति सूत्रं तत्र यः आङ् दृष्टः सः कर्मप्रोचनी संज्ञः स्यात् इत्यर्थः। मर्यादा अभिविधि इति उभयोः अर्थयोः आङ् कर्मप्रोचनी संज्ञः भवति इति फलितार्थः। पञ्चम्यपाङ् परिभिः इति सूत्रम् अप आङ् परि इति कर्मप्रोचनी योगे पञ्चमीं विदधाति। अत्र सूत्रे वर्धनार्थकस्य अप इत्यस्य साहचर्यात् परि इत्यपि वर्धनार्थकः एव गृह्यते यथा अपहरेः संसारः परिहरेः संसारः। अत्र अप परि इति वर्जनार्थं द्योतयतः हरिं वर्जयित्वा संसारचक्रम् इत्यर्थः। यदा तु लक्षणादिरूपाः अर्थाः परि इत्यनेन द्योत्यन्ते तदा तु कर्मप्रोचने युक्ते द्वितीया इति द्वितीयैव। पञ्चम्यपाङ् परिभिः इत्यत्र वर्जनार्थकस्यैव परेः योगे पञ्चमी विधानात् आमुक्तेः संसारः मुक्तेः प्राक् संसारः। अत्र आङ् मर्यादार्थकः आसकलाद् ब्रह्म सकलम् अभिव्याप्य ब्रह्म वर्तते इत्यर्थः। अत्र अभिविध्यर्थे आङ् प्रतिनिधिरूपे अर्थे प्रतिदाने च अर्थे द्योत्ये प्रति इत्यस्य कर्मप्रवचनी संज्ञा भवति। मुख्यस्य अभावे यः तत्सदृशः उपादीयते सः प्रतिनिधिः। दत्तस्य प्रतिनिर्यातनं प्रतिदानं प्रति इत्यस्य कर्मप्रवचनी संज्ञाविधायकं सूत्रं वर्तते प्रतिः प्रतिनिधिप्रतिदानयोः। प्रति इति कर्मप्रोचनी योगे यत्सम्बन्धी प्रतिनिधिः प्रतिदानं वा ततः पञ्चमी भवति। तदर्थं सूत्रमस्ति प्रतिनिधिप्रतिदाने च यस्मात् प्रद्युम्नः कृष्णात् प्रति तिलेभ्यः प्रति यच्छति माषान् इत्यादीनि उदाहरणानि। सम्प्रति पञ्चमीविधायकानि अन्यानि अवशिष्टानि सूत्राणि ज्ञास्यामः। विभाषा गुणे अस्त्रियाम् इति सूत्रम्। अस्त्रियां यः गुणवाचकः शब्दः तस्मात् हेतौ विकल्पेन पञ्चमी भवति इति सूत्रार्थः। पक्षे हेतौ इति तृतीया जाड्यात् बद्धः इति उदाहरणं। जाड्येन बद्धः इति वैकल्पिकः तृतीया प्रयोगः। गुणवाचकात् हेतुः पञ्चमी विधीयते अतः धनेन कुलम् इत्यत्र धनशब्दात् पञ्चमी न भवति तस्य द्रव्यवाचित्वात्। एवमेव अस्त्रियां पञ्चमीविधानेन बुद्ध्या मुक्तः इत्यत्र पञ्चमी न भवति। क्वचिद् द्रव्यवाचकात् हेतोः अपि पञ्चमी दृश्यते यथा धूमाद् अग्निमान्। क्वचित् स्त्रीलिङ्गादपि पञ्चमी दृश्यते यथा नास्ति घटोऽनुपलब्धेः। एतादृशानां प्रयोगाणां साधुत्वाय अस्य सूत्रस्य विभागः आश्रितः। अतैव सिद्धान्तकौमुद्यामुक्तं विभाषा इति योगविभागाद् अगुणे अस्त्रियां च क्वचित् पृथक् विना नाना एतेषां शब्दानां योगे तृतीया विभक्तिः भवति पञ्चमी द्वितीये चापि भवतः। पृथक् रामेण रामात् रामं वा विना रामेण रामात् रामं वा नाना रामेण रामात् रामं वा इत्यादीनि उदाहरणानि। अत्र सूत्रं वर्तते पृथक् विना नानाभिस्तृतीयान्यतरस्याम्। एवमेव करणत्वेन विवक्षितानाम् अद्रव्यवाचकानां स्तोक अल्प कृच्छ कतिपय इत्येतेषां चतुर्णां योगे तृतीया पञ्चम्यौ स्तः यथा स्तोकेन स्तोकाद् वा मुक्तः। अत्र सूत्रं वर्तते कर्णे च स्तोकाल्प कृच्छ कतिपयस्य असत्त्ववचनस्य।
दूरान्तिकार्थकेभ्यः शब्देभ्यः द्वितीया पञ्चमी तृतीया च यथा ग्रामस्य दूरं दूरात् दूरेण वा ग्रामस्य अन्तिकम् अन्तिकात् अन्तिकेन वा अत सूत्रं वर्तते दूरान्तिकार्थेभ्यो द्वितीया च इति अपादानेतरपञ्चम्याः संक्षेपः सम्प्रति पूर्णतां प्रयाति अयं पाठः अस्मिन् पाठे अस्माभिः अनेकानि सूत्राणि अधीतानि पञ्चम्याम् अस्माभिः कारकपञ्चमी कारकेतरपञ्चमी च अधीता कारकपञ्चम्याम् अस्माभिः अपादाने पञ्चमी इति ज्ञातं वयं जानीमः अपादानसंज्ञायाः प्रधानं सूत्रं वर्तते ध्रुवम् अपाये अपादानम् अस्य सूत्रस्य अर्थोऽपि अस्माभिः विस्तरेण ज्ञातः तथा च अपाये साध्ये ध्रुवं यद्वर्तते तद् अपादानसंज्ञं भवति यथा वृक्षात् पर्णं पतति अत्र ध्रुवं तावत् अपाये विश्लेषे यद् उदासीनं भवति तत् ध्रुवम् उच्यते इत्यपि अस्माभिः निर्णीतम् अपि च अस्माभिः अत्र अपादानसंज्ञाविधायकानि अन्यानि सूत्राणि अपि अधीतानि यथा वारणार्थानाम् ईप्सितः जनिकर्तुः प्रकृतिः भुवः प्रभवः एतेषां सूत्राणां व्याख्यानेन सह उदाहरणानि अपि अस्माभिः सम्यक् दृष्टानि पठितानि च इतस्मात् परम् अस्माभिः उपपदपञ्चम्याः सूत्रम् अन्यारादितरर्थे दिक्शब्दाञ्चोत्तरपदाजाहियुक्ते इति अधीतम् अस्य सूत्रस्य अर्थोऽपि अस्माभिः ज्ञातः यत् अन्य आरात् इतर ऋते दिक्शब्द अञ्चोत्तरपद आच आहियुक्ते पञ्चमी विभक्तिः भवति अस्य सूत्रस्य उदाहरणानि अधीत्य व्याख्यानं च अधीत्य अस्माभिः हेतौ पञ्चम्याः सूत्रम् अपि अधीतम् अपि च अस्मिन्नेव पाठे अस्माभिः कर्मप्रोचनीयोगे पञ्चम्याः अपि उदाहरणानि दृष्टानि मन्ये भवन्तः अस्य पाठस्य पुनः पुनः अनुशीलनेन अत्र समागतान् विषयान् सम्यक् ज्ञास्यन्ति धन्यवादाः नमस्काराः